शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते। कार्तवीर्यार्जुनो नाम राजा बाहू सहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यम् च लभ्यते।
कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्
तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते
कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण अष्टद्रव्यं च लभ्यते।